अस्य श्रीललिताकवचस्तव रत्नमन्त्रस्य आनन्दभैरव ऋषिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललितापराम्भादेवता ऐम् बीजम् ह्रीं शक्तिः की श्रीं कीलकम् मम श्रीलिताम्बाप्रसादसिध्यर्थे श्रीललिता कवचस्तव रत्नमन्त्र जपे विनियोगः ध्यानन् श्रीविद्याम् परिपूर्ण मे रुषिखरे बिन्दु त्रिकोणे स्थिताम् वागीशादि समस्त भूतझीम् मञ्चे शिवाकारके कामाक्षीम् करुणारसार्णवमयीम् कामेश्वराङ्कस्थिताम् कांताम चिन्मय काम कोटि निलयाम श्री ब्रह्म विद्याम भजे ककार पातु शीर्षम मेकार पालकम ईकार चाक्षुषी पातु श्रोत्रो रक्षे लकार कह पातु नासाग्रम वक्त्रम वाग्भवः हकारः पातु काण्टं मे सकार स्कन्ददेशकम् ककार हृदयं पातु हकार जतरं तता लकारो नाभिदेशन्तु प्रीङ्कारः पातु गुह्यकम् कामकूटः सधा पातु कटिदेशम् अवैवतु सकारः पातु चोरोमि ककारः पातु जानमि लकारः पातुमेः पातुकूटम् स्वदा पातु, पातु पादौ रक्षतु सर्वधा मूलमन्त्रकृतम् चैतत्कवचं यो जपेन्नरः प्रत्यहं यत प्रातस्तस्य लोकावचं वदाः इति ब्रह्मकृतश्रीलितामूलमन्त्रकवचम्